jānaḥ yadannena dilohati yedāvānasya mahimā ato jāya yascha purushaḥ pādosya viśvābhūtānim tripādasya mṛtannivī tripādottamudaye purushaḥ pādosyeha bhavāt punaḥ tato viśvam yatkāmat sācanānakane abhi tasmāt virādajāyata virājo athi purushaḥ sajāto atyaricchata paścātto vimato puraḥ yat puruheṇa abhidhā devāyajñamadannata vasanto asyādi rājyam Krishma yuddha sharadhavih sartasya sanparitayah trisakta samithakrita deva yajnyan dhanvana avadhan purusham prasham tayajnyam parhishi prokshanne purusham dhadamakratah tena deva ayajanta sadhyarishayasthaye tasmāt vijñāt sarva-hutaḥ samvṛtam vṛṣa-rājyam aśokastāgastakrevāyavyāne āranyāt rāmyāścaye tasmāt vijñāt sarva-hutaḥ rucasāmāni jagmire chandāgamsa jagmire tasmāt yajastasmādajāyata tasmādasvāha jāyanta yege ca bhayādataḥ kāmoha jagmire tasmāt tasmāt jātāḥ jāpayaḥ yat purusham yatatuḥ kathitānyakalpayan mukhagyamasya kau bāhu kāvūrūpādā ucyete brāhmaṇoḥ sa mukhamāsīt ततस्य यत्वेश्यः पद्धातुं सूत्रोऽजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रस्थाभ्यश्च कानाद्वायुरजायत आभ्याः आसीदन्तरिक्षम् शेषाद्यौ समवर्तत पद्भ्या भूमिर्दिश श्रोतात् लोकाकं न कल्पयन् वेदाहमेतं पुरुषं महान्तम् नित्यमनन्तमसस्तु काले सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताच्च मुदा जहाद शक्रप्रविद्वान् प्रदिशश्च दस्रः तमेवं विद्वानमृतैः भवति मान्यः पञ्चामयनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्यस्सम्भोधपृथिव्येदसाश्च विश्वकर्मणः समबद्धधाति तस्य तुष्टापि तद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् नित्यवर्णन्तमसस्परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पञ्चा विद्यते
वृजं ब्राह्मं जनयन्तः देवानग्रेतः ब्रह्मन् यत्सैवं ब्राह्मणो विद्यात् तस्य देवामसन्वसेः ईष्टते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्रानि रूपम् अश्विनौ व्याप्तम् इष्टं मनिधान अमं मनिधान सर्वं मनिधान ॐ शान्ति शान्ति शान्तिः नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जायम् उदीरयेत् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जायम् उदीरयेत् नारायणं नमस्कृत्य शं चतुष्पदे ॐ